वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। अहं हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अस्मि। अद्य ईदूतौ च सप्तम्यर्थे इति सूत्रमधिकृत्य अध्यापयामि। भवतां सर्वेषां सौकर्याय ईदूतौ च सप्तम्यर्थे इति सूत्रम् अधिकृत्य सिद्धान्तकौमुद्यनुसारेण संग्रहेण वदामि। ईदूतौ च सप्तम्यर्थे इति पदच्छेदः। त्रिपदं सूत्रमिदम्। ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रात् प्रगृह्यम् इत्यनुवर्तते। शब्दस्वरूपं विशेष्यं स्वीकृत्य तस्य ईदूतोः विशेषणत्वात् तदन्तविधिः। एवञ्च ईदूदन्तं सप्तम्यर्थे वर्तमानं यच्छब्दस्वरूपं तत् प्रगृह्यसंज्ञकं स्यात् इति सूत्रार्थः। एवं अन्ये मुख्याः अंशाः संग्रहेण उच्यन्ते। ईदूतौ सप्तमीत्येव वार्तिकं नार्थः अर्धग्रहणेन लुप्ते अर्धग्रहणात् भवेत् एकं वार्तिकं। पूर्वस्य चेत् सवर्णोऽसावाडाम्भावः प्रसज्यते। वचनाद् यत्र दीर्घत्वं धृतिं न शुष्कं सरसी शयानं ज्ञापकं स्यात् तदन्तत्वे मा वा पूर्वपदस्य भूत् इति एते मुख्याः अंशाः वर्तन्ते। इदानीम् अस्य पाठस्य उपोद्घातः मया उच्यते। यतः प्रागेव मया ईदूतौ च सप्तम्यर्थे इति सूत्रस्य सिद्धान्तकौमुदीम् अनुसृत्य अर्थः प्रोक्तः। पुनरेकवारं संग्रहेण मया उच्यते। अत्र ईदूदेद्विवचनं प्रगृह्यमिति सूत्रात् प्रगृह्यमित्यनुवर्तते। शब्दस्वरूपं विशेष्यम् अध्याहृत्य तस्य ईदूतोः विशेषणत्वं स्वीकृत्य तत्र येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिम् अङ्गीकृत्य ईदूदन्तं सप्तम्यर्थे वर्तमानं शब्दस्वरूपं प्रगृह्यसंज्ञं स्यात् इति सूत्रार्थः फलति। सोमो गौरी अधिश्रितः इत्यत्र गौरीशब्दः सप्तम्यर्थे वर्तमानः ईकारान्तः इति कृत्वा तत्र प्रगृह्यसंज्ञा भवति, प्रकृतिभावोऽपि भवति। अनन्तरम् अर्धग्रहणं किमर्थम् इत्याशङ्क्य वृत्तावर्धान्तरोपसङ्क्रान्ते मा भूत् इति सिद्धान्तकौमुद्याम् उक्तम्। वाप्यामश्वः वाप्यश्वः इति समासे वापी शब्दार्थः केवलं वापीमात्रं न भवति, किन्तु अश्वरूप अर्थमपि सः शब्दः बोधयति। अतः केवलं सप्तम्यर्थे वर्तमान शब्दः अयं न भवति इति कृत्वा अत्र प्रगृह्यसंज्ञा न भवति इत्युक्तं। पुनः महाभाष्ये यदा अयं विषयः आगच्छति पुनः विवरणम् अहं करोमि। अनन्तरम् ईदूतौ सप्तमीत्येव इति भाष्यकारैः प्रथमतः वार्तिकम् आरब्धम्। ईदूतौ सप्तमी इत्येव सूत्रमस्तु। अर्धग्रहणं किमर्थम् इति तैः प्रश्नः कृतः। तत्र ईदूतौ इत्यस्य ईदूदन्तम् इत्यर्थः। सप्तमी सहचरितं यत् ईदूदन्तं तत् प्रगृह्यसंज्ञकं भवति। अथवा
सप्तम्यां परतः यद् ईदूदन्तं तत् प्रगृह्यसंज्ञकं भवति इति वा अर्थः। एवञ्च सोमो गौरी अधिश्रितः इत्यत्र गौरी शब्दः ईकारान्तः सप्तमी सहचरितः इति कृत्वा तत्र प्रगृह्यसंज्ञा भवति इति। इदानीम् इदं वार्तिकम् आरब्धं लुप्ते अर्धग्रहणात् भवेत्। यत्र प्रत्ययः लुप्तः भवति तत्र प्रगृह्यसंज्ञा सिद्ध्यर्थम् अर्धग्रहणम् आवश्यकम्। गौरी अधिश्रितः इत्यत्र गौरी शब्दात् सप्तमी एकवचने सुपां सुलुक् इति सूत्रेण तस्य लुकि गौरी इति रूपं भवति गौर्याम् इत्यर्थः। एवञ्च तत्र सप्तम्याः लुकि सप्तम्यर्थे वर्तमानम् इत्युक्तावेव तत्र प्रगृह्यसंज्ञा सिद्ध्यति, अतः अर्धग्रहणम् आवश्यकम् इति। पुनः एवं वार्तिकम् आरब्धम् अत्र पूर्वसवर्णदीर्घ एव कृतः। कथमित्युक्तौ गौरी ङी इति स्थिते सुपां सुलुक् इति सूत्रेणैव पूर्वसवर्णदीर्घः क्रियते, अतः गौरी ङी पूर्वसवर्णदीर्घे गौरी इति रूपं भवति, परादिवद्भावेन सप्तमी तत्र भवति। एवञ्च अर्धग्रहणं मास्तु, परादिवद्भावेन सप्तम्यन्तत्वात् भवति किल इत्युक्तौ अत्र पूर्वसवर्णदीर्घः वक्तुं नैव शक्यते। पूर्वसवर्णदीर्घं बाधित्वा तत्र ङेरां नद्यां नीभ्यः इति सूत्रेण ङेः आम्भावः प्रसज्यते, आण्णद्याः इति सूत्रेण आडागमोऽपि प्रसज्यते। अतः गौरी इति रूपं पूर्वसवर्णदीर्घेण वक्तुं नैव शक्यते, अतः अत्र पूर्वसवर्णदीर्घः नास्ति। तर्हि ईदूतौ सप्तमी इत्युक्तौ सर्वत्र सप्तम्याः लुगेव कृतः इति कृत्वा ईकाररूपसप्तम्याः ऊकाररूपसप्तम्याश्च कुत्राप्यसत्वात् तत्र वचनसामर्थ्यात् तत्र भवति इत्युच्यते। धृतिं न शुष्कं सरसी शयानम् इति। तत्र सरशब्दात् सप्तमी एकवचने ङिप्रत्यये दीर्घे सरसी इति रूपं, तत्र सप्तमी विभक्तिः ईकारः तत्र वर्तते इति कृत्वा ईदूतौ सप्तमी इति सूत्रस्य तत्र चारितार्थ्यं वक्तुं शक्यते इति पुनः प्रश्नः आगतः। समाधानं तत्रापि सरसी यदि इति। तत्र सरसी शब्द एव स्वीक्रियते। केषुचित् प्रान्तेषु सरस् सकारान्त शब्दः, केषुचित् प्रान्तेषु सरसी शब्दः प्रयोज्यते। एवञ्च अत्रापि सरसी शब्दात् सप्तम्येकवचने तस्य लुगेव भवति। एवञ्च ईदूतौ सप्तमी इति इत्युक्तौ कुत्रापि सप्तम्याः अभावात् तत्र सप्तम्यर्थे वर्तमानमेव स्वीक्रियते वचनसामर्थ्यात् इत्युक्तौ अर्धग्रहणं व्यर्थमेव किल इति पूर्वपक्षे प्राप्ते सत्यम्। अर्धग्रहणं व्यर्थं सत् ज्ञापकं भवति।
इति तत्र ज्ञापकं स्यात् तदन्तत्वे इति वार्तिककारैः एकं वार्तिकम् आरब्धम्। न प्रगृह्यसंज्ञायां प्रत्ययलक्षणं भवति इति। अस्य प्रयोजनम् एतादृशज्ञापनस्य प्रयोजनं कुमार्योरगारं कुमार्यगारं वध्वोरगारं वध्वगारम् इत्यत्र ईदूदेद्विवचनं प्रगृह्यमिति सूत्रे यः तृतीयपक्षः उक्तः ईदाद्यन्तं द्विवचनान्तमिति, तत्र द्विवचनान्तत्वं कथं वक्तव्यं वस्तुतः सुपोधातुप्रातिपदिकयोः इति सूत्रेण सुब्लुकृतः तत्र कुमारी अगारा इत्यत्र कथं वक्तव्यम् ईकारान्तत्वं सहजतया वर्तते द्विवचनान्तत्वं ओस् इति द्विवचनान्तत्वं प्रत्ययलक्षणेन इति कृत्वा ईदाद्यन्तं यद्विवचनान्तमिति पक्षे तत्र प्रगृह्यसंज्ञापत्तिः, परन्तु न प्रगृह्यसंज्ञायां प्रत्ययलक्षणमिति उक्तत्वात् अत्र प्रत्ययलक्षणस्य अभावात् प्रकृतिभावस्य आपत्तिः नास्ति, कुमार्यगारमिति रूपं भवति। एवञ्च प्रकृतेपि सोमो गौरी अधिश्रितः इत्यत्रापि गौरीशब्दात् ङिप्रत्ययस्य लुकि प्रत्ययलक्षणस्य अभावात् तत्र प्रगृह्यसंज्ञाप्राप्त्यर्थम् अर्धग्रहणं चरितार्थम्। अथवा अर्धग्रहणस्य अन्यत् प्रयोजनमप्युक्तं मा वा पूर्वपदस्य भूत् इति। वाप्यामस्वः वाप्यस्वः इति समासे वापी शब्दः ईकारान्तः पूर्वपदं वर्तते, तत्र प्रगृह्यसंज्ञा वारणार्थं सूत्रे अर्थग्रहणम् आवश्यकम् इति। अस्य तु विषयस्य विवरणं तस्य अंशस्य कथनसन्दर्भे अहं वदामि। इदानीं प्रथमतः भाष्यस्थविषयकथनात् प्राक् ईदूतौ च सप्तम्यर्थे इति सूत्रस्य सामान्यतः अर्थः सोदाहरणं मया उच्यते। सप्तम्यर्थे पर्यवसन्नम् ईदूदन्तं प्रगृह्यं स्यात् इत्यर्थः। इतः प्रागेव मया उपोद्घाते मया उक्तं तत्र ईदूदेद्विवचनं प्रगृह्यम् इति प्रगृह्यम् इत्यनुवर्तते। शब्दस्वरूपं विशेष्यम् अध्याहृत्य तत्र ईदूतोः विशेषणत्वात् येन विधिस्तदन्तस्य इति तदन्तविधिं स्वीकृत्य सप्तम्यर्थे पर्यवसन्नम् ईदूदन्तं प्रगृह्यं स्यादिति सूत्रार्थः अस्माभिः उक्तः। सोमो गौरी अधिश्रितः इत्यत्र गौरीशब्दात् ङिप्रत्यये सुपां सुलुक् इति सूत्रेण छन्दसि ङिप्रत्ययस्य लुकि गौरी इति रूपं भवति, तस्य अर्थः गौर्याम् इति। एवञ्च सप्तम्यर्थे पर्यवसन्नम् ईदूदन्तं गौरी इति शब्दः प्रगृह्यसंज्ञकः भवति। अतः प्लुतप्रगृह्य अचिनित्यमिति सूत्रेण प्रकृतिभावे सन्धिकार्यं न भवति। एवं मामकी तनु इत्युदाहरणं। मामकी इत्यस्य मामक्याम् इत्यर्थः, तनु इत्यस्य तन्वाम् इत्यर्थः। मामकी ङी इति स्थिते तत्रापि ङिप्रत्ययस्य लुकु, तनु ङी इति स्थिते तत्रापि ङिप्रत्ययस्य लुक्। एवञ्च सप्तम्यर्थे वर्तमानम् ईकारान्तमित्युक्तौ मामकी इति शब्दस्वरूपम्। एवं सप्तम्यर्थे पर्यवसन्नम् ऊकारान्तमित्युक्तौ तनु इति शब्दस्वरूपम्। तत्र कुत्र प्रयोजनं भवति इत्युक्तौ पदपाठे प्रगृह्य संज्ञकेभ्यः इति शब्दस्य अवश्यं प्रयोगः वर्तते इति कृत्वा पदपाठे मामकी इति तनु इति इत्यत्र प्रगृह्यसंज्ञायाः सद्भावात् सन्धिकार्यं न भवति, प्रकृतिभाव एव भवति। मामकी इति तनु इति इत्येव
रूपं भवति। अनन्तरं सिद्धान्तकौमुद्याम् अर्धग्रहणं किमर्थम् इत्युक्त्वा वृत्तावर्धान्तरोपसङ्क्रान्ते मा भूत् वाप्यामश्वः वाप्यस्वः इत्युक्तं। तत्र वापी शब्दः सप्तम्यन्तः वस्तुतः समासे सुपोधातु प्रातिपदिकयोः सूत्रेण सुपः लुक् जातः। तत्र अर्धग्रहणेन केवलं सप्तम्यर्थस्य भानं नास्ति, उत्तरार्थस्यापि उत्तरपदस्य अर्धोऽपि तेन बोध्यते इति कृत्वा तत्र अनेन सूत्रेण प्रगृह्यसंज्ञा न भवति इति संक्षेपतः तत्र सिद्धान्तकौमुद्यां यः अर्थः वर्णितः सः अर्थः भवतां सौकर्याय मया उक्तः। अत्र भाष्यकारैः इदं प्रथमं वार्तिकम् आरब्धम् ईदूतौ सप्तमीत्येव इति। भाष्यकाराणाम् अयमाशयः ईदूतौ सप्तमी इत्येव सूत्रमस्तु, अर्धग्रहणं मास्तु इति। ईदूतौ सप्तमी इत्युक्तौ कः अर्थः फलति इति एकं वारम् आलोचनीयम्। ईदूतौ इत्यस्य ईदूदन्तम् इत्यर्थः कल्पितः, सप्तमी सहचरितम् ईदूदन्तं प्रगृह्यसंज्ञकं स्यात् इति एकः अर्थः। अथवा सप्तमी इति लुप्तसप्तम्यन्तम् इति स्वीकृत्य सप्तमी इत्यस्य सप्तम्याम् इत्यर्थं स्वीकृत्य सप्तम्यां परतः यत् ईदूदन्तं तत् प्रगृह्यसंज्ञकं स्यात् इति वा अर्थः कल्प्यते। इदानीं सोमो गौरी अधिश्रितः इत्यत्र गौरी ङि इति स्थिते सुपां सुलुक् इति सूत्रेण ङिप्रत्ययस्य लुक् कृतः। तत्र लुप्तायामपि सप्तम्यां प्रत्ययलक्षणेन तत्र सप्तम्याः सद्भावात् सप्तमी सहचरितं यद् ईदूदन्तम् इति पक्षे वा सप्तम्यां परतः ईदूदन्तम् इति पक्षे वा प्रगृह्यसंज्ञा भविष्यति। एवञ्च प्रत्ययलक्षणेन निर्वाहे तत्र सोमो गौरी अधिश्रितः इत्यादौ इष्टार्थसिद्धौ अर्धग्रहणं मास्तु इति पूर्वपक्षः आगतः। लुप्ते अर्थग्रहणात् भवेत् इति अन्यद्वार्तिकम् इदानीं प्रवर्तते। अयि भोः, सोमो गौरी अधिश्रितः इत्यत्र तत्र सप्तम्यां लुप्तायां प्रगृह्यसंज्ञा न प्राप्नोति, तच्च अंतरेण यत्नं न सिद्ध्यति। कश्चन यत्नः कार्यः तत्र प्रगृह्यसंज्ञार्थं, सः यत्न एव अर्धग्रहणम्। अतः इदानीं किमस्ति, ईदूतौ च सप्तमी इत्युक्तौ सोमो गौरी अधिश्रितः इत्यत्र प्रगृह्यसंज्ञायाः अप्राप्तौ अर्धग्रहणं कर्तव्यम्। अर्धग्रहणे सति सप्तम्यर्थे विद्यमानं शब्दस्वरूपं गौरी इति भवति, अतः तत्र प्रगृह्यसंज्ञा प्रवर्तते इति। अत्र भाष्याशयः प्रदीपोद्योतयोः एवं वर्णितः। अयि भोः, प्रत्ययग्रहणे तदन्तग्रहणं स्वीकृत्य भवद्भिः किमुक्तम्, ईदाद्यन्तं यत् सप्तम्यन्तं तत् प्रगृह्यसंज्ञकं स्यात् इत्यर्थः भवद्भिः स्वीकृतः। एवञ्च प्रत्ययलक्षणेन सप्तम्यन्तत्वं स्वीकृत्य तत्र प्रगृह्यसंज्ञा प्रवर्तते किल, को दोषः इति पूर्वपक्षिभिः आशंकितः। परन्तु वस्तुतः
एवं वक्तुं नैव शक्यते। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा। यत्र संज्ञायाः विधिः भवति तत्र प्रत्ययग्रहणे तदन्तग्रहणं नैव वर्तते। सुप्तिङन्तं पदमिति सूत्रे अन्तग्रहणेन इदं ज्ञापितम्। अन्यथा तत्रापि शब्दस्वरूपं विशेष्यम् अध्याहृत्य सुप्तिङोः विशेषणत्वात् तदन्तविधिं स्वीकृत्य सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इत्यर्थलाभे तत्र अन्तग्रहणं व्यर्थं सतु एतां परिभाषां ज्ञापयति संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। एवञ्च अत्र ईदूतौ च सप्तमी इत्यत्र सप्तमी इत्येव वक्तव्यं। सप्तम्यन्तम् इत्यर्थः कथं वा वक्तुं शक्यते? नैव शक्यते। एवञ्च इतः प्राक् भवद्भिः किमुक्तम्? ईदाद्यन्तं यत् सप्तम्यन्तम् इत्यर्थलाभात् प्रत्ययलक्षणेन सप्तम्यन्तत्वं तत्र वर्तते इति भवद्भिरुक्तं। परन्तु अत्र एवं व्याख्याने नाम ईदूतौ सप्तमी इत्येव व्याख्याने कुतः इत्युक्तौ अत्र सप्तमी इति अत्र प्रगृह्यसंज्ञाविधिः इति कृत्वा सप्तमीपदेन सप्तम्यन्तं स्वीकर्तुं नैव शक्यते इति कृत्वा सप्तमी इत्येव वक्तव्यम्। इदानीं किमस्ति? सोमो गौरी अधिश्रितः इत्यत्र गौरीशब्दात् सप्तम्याः लुक् कृतः। प्रत्ययलक्षणेन तत्र ङिप्रत्ययस्य सत्वम् अस्माभिः वक्तव्यम्। परन्तु प्रत्ययलक्षणं कथं वा वक्तुं शक्यते? इदानीं यत्र प्रत्ययं निमित्तीकृत्य यत्र अन्यस्य कार्यं भवति तत्र प्रत्ययलक्षणं वक्तव्यम्। अत्र प्रत्ययस्य ईकारस्य सप्तम्याः ईकारस्यैव प्रगृह्यसंज्ञा। अतः प्रत्ययलक्षणं नैव वक्तुं शक्यते। यतः यदा ईदूतौ च सप्तमी इत्युक्तं संज्ञिनी सप्तमी एव भवति। सप्तम्या एव संज्ञिनीत्वम्। अतः इतः प्राक् मया किमुक्तं? प्रत्ययं निमित्तीकृत्य यत्र अन्यस्य कार्यं विधीयते तत्र किल प्रत्ययलक्षणं वक्तव्यम्। अतः अर्धग्रहणम् अवश्यं कर्तव्यमिति। अर्धग्रहणे कृते सति किं भवति? इयं संज्ञा अर्धनिमित्ता न तु प्रत्ययनिमित्ता। अतः प्रत्ययलक्षणं स्वीकृत्य अथवा अर्धग्रहणं वर्तते इति कृत्वा सप्तम्यर्थे वर्तमानं यत् शब्दस्वरूपम् इति उक्त्वा गौरीशब्दं स्वीकृत्य तत्र प्रगृह्यसंज्ञा वक्तुं शक्यते। अतः अवश्यम् अर्धग्रहणं कर्तव्यम्। सोमो गौरी अधिश्रितः इत्यत्र सप्तमी लुप्ता वर्तते। इतः प्राक् मया उक्तं सप्तम्याः लुकि तस्य प्रत्ययस्य प्रत्ययलक्षणं वक्तुं नैव शक्यते इति मया निरूपितं। यदा प्रत्ययलक्षणं वक्तुं नैव शक्यते तदानीं प्रगृह्यसंज्ञा न प्राप्नोति। ईदूतौ सप्तमी इति कथने सति तत्र प्रगृह्यसंज्ञा न प्राप्नोति। अतः अर्धग्रहणं कर्तव्यम्। अर्धग्रहणे सति किं भवति? इयं संज्ञा अर्धनिमित्ता भवति न तु प्रत्ययनिमित्ता इति कृत्वा प्रत्यये लुप्तेपि प्रगृह्यसंज्ञा भवति इति अस्माभिः उक्तम्। इदानीं किमुच्यते? अयि भोः, गौरी ङि इत्यत्र ङिप्रत्ययस्य लुक् न कृतः, किन्तु सुपांसुलुक् इति पूर्वसवर्णदीर्घः कृतः, गौरी इति रूपम्। एवञ्च
परादिवद्भावेन तत्र सप्तमी अस्ति। ईकारस्य एकादेशस्य सवर्ण पूर्वसवर्णदीर्घस्य परादिवद्भावेन सप्तमीत्वमस्ति। एवञ्च ईदु अर्धग्रहणं मास्तु। ईदूतौ सप्तमी इत्युक्तावपि सप्तम्याः ईकारस्य सम्भवात् अत्र प्रगृह्यसंज्ञा सिद्ध्यति किल इति एकः संशयः अस्ति। अत्रेदं समाधानं पूर्वस्य चेत् सवर्णोऽसौ आडाम्भावः प्रसज्यते इति पूर्वस्य चेत् सवर्णोऽसावाडाम्भावः प्रसज्यते इति। असौ यदि पूर्वस्य सवर्णः चेत् सप्तम्याः लुक् नास्ति किन्तु पूर्वसवर्णः इति यद्युच्यते तर्हि आडाम्भावः प्रसज्यते। आडागमः प्रसज्यते, आम्भावश्च प्रसज्यते। कथमित्युक्तौ गौरी ङी इति स्थिते लोके किं प्रयोज्यते अस्माभिः? गौर्याम् इति प्रयोज्यते। अत्र पूर्वसवर्णदीर्घं बाधित्वा ङेरां नद्यां नीभ्यः इति सूत्रेण ङेः आमादेशः, आण्नद्याः इति सूत्रेण आडागमश्च स्यातां गौर्याम् इति रूपेण भाव्यम्। अतः अत्र पूर्वसवर्णः कृतः इति नैव वक्तुं शक्यते, किन्तु सुपांसुलुक् इति सूत्रेण ङिप्रत्ययस्य लुगेव कृतः इति अस्माभिः वक्तव्यम्। एवञ्च यदा लुक् कृतः तदा ईदूतौ सप्तमी इति यद्युच्यते तदा प्रगृह्यसंज्ञा न प्राप्नोति। इतः प्राक् मया उक्तम् एकवारं स्मारयामि। सप्तं यन्तम् इत्यर्थः नैव वक्तुं शक्यते, यतः संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। यदि सप्तं यन्तं यद्युच्येत तदा प्रत्ययलक्षणं वक्तुं शक्येत, परन्तु ईदूतौ सप्तमी इत्येव अस्ति। एवञ्च प्रत्ययलक्षणं सप्तम्याः लुकि तस्याः प्रत्ययलक्षणं नैव वक्तुं शक्यते। कुतः? प्रत्ययनिमित्तं यत् अन्यस्य कार्यं तदानीमेव प्रत्ययलक्षणम्। एवञ्च तत्र ईकाररूप सप्तम्याः अभावात् गौरी अधिश्रितः इत्यत्र प्रगृह्यसंज्ञा न प्राप्नोति इति कृत्वा प्रगृह्यसंज्ञासिद्ध्यर्थम् अर्धग्रहणम् आवश्यकमेव। एतावत्पर्यन्तं सोमो गौरी अधिश्रितः इत्यत्र प्रगृह्यसंज्ञासिद्ध्यर्थम् अर्धग्रहणम् आवश्यकम् इति वर्णितम् अस्माभिः। इदानीं किमुच्यते? अयि भोः, ईदूतौ सप्तमी इति सूत्रं कृतं, कुत्रापि ईदूतौ सप्तमी न स्तः, सर्वत्र लुगेव कृतः। अतः वचनात् नाम ईदूतौ सप्तमी प्रगृह्य संज्ञकौ भवतः इति प्रगृह्यसंज्ञावचनसामर्थ्यात् अत्र प्रगृह्यसंज्ञा भविष्यति। सप्तम्याः लुक् कृतेपि अत्र प्रगृह्यसंज्ञा भविष्यति। अतः अत्र प्रगृह्यसंज्ञासिद्ध्यर्थम् अर्धग्रहणं नावश्यकं। वचनसामर्थ्यादेव प्रगृह्यसंज्ञा सिद्ध्यति, अर्धग्रहणं मास्तु इति। अत्र प्रदीपे भाष्यकाराणाम् आशयः एवं वर्णितः। तत्र सर्वत्र लुक्कृतः इति कृत्वा कुत्रापि ईकाररूपायाः ऊकाररूपायाश्च सप्तम्याः अभावात् तत्र सप्तमी पदं सप्तमी सहचरिते लाक्षणिकमिति वदामः। एवञ्च सप्तमी सहचरितौ ईदूतौ प्रगृह्यसंज्ञकौ स्तः इति वर्णयामः। एवञ्च सोमो गौरी अधिश्रितः इत्यत्र सप्तम्याः अभावेपि सप्तमी सहचरितस्य ईकारस्य सम्भवात् तत्र प्रगृह्यसंज्ञा सिद्ध्यति इति। तत्रैव प्रदीपे उक्तं
मुख्यार्थकल्पनायाः अभावे गौणीकल्पना स्वीक्रियते इति। अत्र मुख्यार्थकल्पना सप्तमी ईदूतौ इति तादृशी कल्पना कर्तुं नैव शक्यते इति कृत्वा गौणीकल्पना सप्तमी सहचरित ईदूतौ इति क्रियते इति कृत्वा अत्र न कोऽपि दोषः, अतः अर्धग्रहणं व्यर्थम् इत्यागतम्। एतावत्पर्यन्तं किमुक्तम्? ईदूतौ सप्तमी इति वचनसामर्थ्यात् सोमो गौरी अधिश्रितः इत्यत्र प्रगृह्यसंज्ञा प्रवर्तते, अतः अर्धग्रहणं मास्तु इति। भोः, वचनसामर्थ्यकल्पना कथं कर्तुं शक्यते? ईदूतौ सप्तमी इति वचनस्य प्रयोजनं वर्तते। कुत्र? यत्र सप्तम्याः दीर्घत्वम् उच्यते। धृतिं न शुष्कं सरसी शयानम् इति ऋग्वेदमन्त्रः। अत्र सरस् शब्दात् सप्तमी एकवचने ङिप्रत्यये सरस् इ इति स्थिते इयाडियाजीकाराणामुपसंख्यानम् इति सूत्रेण वार्तिकेन वा भवतु इत्यनेन ङिशब्दस्य इकारस्य ईकारः कृतः सरसी इति रूपम्। एवञ्च ईकारः सप्तमी कुत्रचित् लब्धा इति कृत्वा तत्र प्रगृह्यसंज्ञा प्रवर्तनार्थम् ईदूतौ सप्तमी इति सूत्रं चरितार्थम् एवञ्च सामर्थ्यकल्पना नैव कर्तुं शक्यते। गौरी अधिश्रितः इत्यत्र प्रगृह्यसंज्ञा न प्राप्नोति, तत्र प्रगृह्यसंज्ञा सिद्ध्यर्थम् अर्धग्रहणम् आवश्यकमेव। अर्धग्रहणं व्यर्थम् इति कथं भवद्भिः वक्तुं शक्यते? तत्र ईदूतौ सप्तमी इति न्यासस्य कुत्रचित् सार्धक्य संभवात्। इदानीम् अस्माभिः किमुक्तं? सरसी शब्दे यत्र सप्तम्येकवचनस्य ईकारः कृतः तत्र ईदूतौ च सप्तमी इति सूत्रं चरितार्थमिति अस्माभिरुक्तम्। इदानीं किमुच्यते? तत्रापि सरसी यदि इति वार्तिकम्। तत्रापि धृतिं न शुष्कम् इत्यादि मन्त्रे सरसी शब्दः तत्र सरसी इत्येव प्रातिपदिकशब्दः स्वीक्रियते। सरसी शब्दात् सप्तमी एकवचने ङिप्रत्यये तत्र ङिप्रत्ययस्य लुकि सरसी शब्दः प्रवृत्तः। एवञ्च सरसी इति ईकारान्तशब्दः तत्रापि सप्तम्याः लुकु। एवञ्च ईदूतौ सप्तमी इति सूत्रस्य तत्रापि चारितार्थ्यं नास्ति, ईकाररूप सप्तम्याः तत्र असत्वात्। कुत्रचित् प्रान्ते सरस् शब्दार्थे सरसी शब्दः प्रयोज्यते। दक्षिणापथे हि सरांसि इत्यर्थे सरस्यः इति शब्दः प्रयोज्यते। अतः सरसी शब्दः प्रसिद्धः वर्तते। एवञ्च तं सरसी शब्दं स्वीकृत्य तत्र सप्तम्याः लुकम् अङ्गीकृत्य यदि सरसी शब्दः साध्यते तर्हि तत्र ईदूतौ सप्तमी इति सूत्रस्य चारितार्थ्यं नैव वक्तुं शक्यते। अतः वचनसामर्थ्यात् सर्वत्र लुप्तायामपि सप्तम्यां प्रगृह्यसंज्ञा भविष्यति इति वदामः। सोमो गौरी अधिश्रितः इत्यत्रापि प्रगृह्यसंज्ञा सिद्ध्यति इति वदामः। अतः अर्धग्रहणं मास्तु इति पूर्वपक्षः तदवस्थितः। एवञ्च अर्धग्रहणं व्यर्थं सत् ज्ञापयति, न प्रगृह्यसंज्ञायां प्रत्ययलक्षणं भवति इति।
ज्ञापने प्रयोजनं कुमार्योरगारं कुमार्यगारं वध्वोरगारं वध्वगारम् इति। तत्र इदम् अवश्यं स्मर्तव्यम्। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्य अर्धवर्णनसन्दर्भे यः तृतीयपक्षः उक्तः ईदाद्यन्तं यद्विवचनान्तमिति, ईदाद्यन्तं द्विवचनान्तमिति चेत् लुकि प्रतिषेधः इति वार्तिकम् उक्त्वा सप्तम्याम् अर्थग्रहणं ज्ञापकं प्रत्ययलक्षणप्रतिषेधस्य इति अन्यद्वार्तिकमुक्तं। तत्रैव कुमार्योः अगारं कुमारी अगारम् इत्यवस्थायां कुमारी शब्दः ईकारान्तः वर्तते। प्रत्ययलक्षणेन द्विवचनान्तत्वमपि तत्र वर्तते। अतः प्रगृह्यसंज्ञायाः आपत्तिः प्रकृतिभावः स्यात् इति। तत्र इदानीं किं ज्ञापितं, न प्रगृह्यसंज्ञायां प्रत्ययलक्षणं भवति इति। अत्र ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्यसंज्ञा क्रियते, प्रगृह्यसंज्ञायां कर्तव्यायां प्रत्ययलक्षणं न भवति। प्रत्ययलक्षणस्य अभावात् द्विवचनान्तत्वाभावात् कुमार्यगारम् इत्यादौ प्रगृह्यसंज्ञा न भवति। एवञ्च न प्रगृह्यसंज्ञायां प्रत्ययलक्षणं भवति इति ज्ञापनात् ईदूतौ च सप्तमी इति प्रकृत प्रगृह्यसंज्ञाविधायक सूत्रेपि सोमो गौरी अधिश्रितः इत्यत्र यत्र सप्तम्याः लुक्कृतः तत्र ईदूतौ सप्तमी इत्युक्तौ प्रत्ययलक्षणस्य अभावात् ईकारस्य सप्तम्याः अभावात् प्रगृह्यसंज्ञा न प्राप्नोति। अतः प्रगृह्यसंज्ञा सिद्ध्यर्थं तत्र अर्थग्रहणं चरितार्थम्। एवञ्च किमागतम् इदम् अर्थग्रहणं न प्रगृह्यसंज्ञायां प्रत्ययलक्षणं भवति इति ज्ञापनार्थं कृतमिति अस्माभिः मन्तव्यम्। मा वा पूर्वपदस्य भूत् इति अन्यद्वार्तिकम्। अस्य अर्थपदस्य अन्यत् प्रयोजनं वर्ण्यते। वाप्यामस्वः वाप्यस्वः इति एवं नद्यामातिः नद्यातिः इति वापी अश्वः इत्यवस्थायां नदी आतिः इत्यवस्थायां पूर्वपदस्य वापी शब्दस्य नदी शब्दस्य च प्रगृह्यसंज्ञा मा भूत् इत्येवमर्थं तत्र अर्थग्रहणं कृतम्। अयि भोः, अर्थग्रहणे क्रियमाणेऽपि कथमत्र प्रगृह्यसंज्ञा वार्यते इत्युक्तौ वृत्तिद्वयमस्ति, जहस्वार्था वृत्तिः अजहस्वार्था वृत्तिः इति। वयं जहस्वार्था वृत्तिं स्वीकुर्मः। एवञ्च समासस्य घटकतया यानि पदानि भवन्ति तानि पदानि स्वार्थं त्यजन्ति। विशिष्टस्य समासस्येव अर्धवत्वं भवति। इदमेव शास्त्रे एकार्थीभावसामर्थ्यमिति वयं वर्णयामः। एवञ्च पूर्वपदम् उत्तरपदञ्च सर्वदा अनर्थकं। यथा वर्णानाम् आनर्थक्यम् एवं पूर्वोत्तरपदयोरपि आनर्थक्यम्। एवञ्च अत्र सप्तम्यर्थ एव नास्ति। अतः अर्धग्रहणे सति वापी अश्वः इत्यवस्थायां नदी आतिः इत्यवस्थायां च प्रगृह्यसंज्ञा न भवति। अयि भोः, भवद्भिः जहस्वार्थावृत्तौ न दोषः इत्युक्तं, तर्हि अजहस्वार्थावृत्तौ दोषः वर्तते एव किल। अजहस्वार्थावृत्तौ समासघटकपदानामपि अर्थः वर्तते किल, सप्तम्यर्थः वर्तते किल। वापी अश्वः इत्यत्र कुतः प्रगृह्यसंज्ञा न भवति इत्युक्तौ अजहस्वार्थायामपि न दोषः समुदायार्थः अभिधीयते इति। वापी अश्वः इत्यवस्थायां वापी शब्दः स्वार्थं बोधयति। एवं उत्तरपदस्य अर्थमपि
अश्वरूपार्थमपि बोधयति। कथं पांसूदकवत् संसृष्टरूपेण एषः अर्थः बोध्यते, पृथक्तया सप्तम्यन्तार्थस्य बोधः नास्ति। यत्र अर्थग्रहणसामर्थ्यात् अर्थग्रहणप्रवेशात् यत्र असंसृष्टः सप्तम्यर्थः बोध्यते तत्रैव प्रगृह्यसंज्ञा इति कथनात् तादृशस्य अर्थस्य समासे असत्वात् अत्र प्रगृह्यसंज्ञा न भवति। एवं रीत्या ईदूतौ च सप्तम्यर्थे इति सूत्रं सम्पूर्णतया मया व्याख्यातम्।